रेखा और आभास इति एतेषां प्रणवः माया इत्यर्थः विकृतम् और मूर्त्याभासः अपि कृतं। मूर्त्याभासेन शयितम्। तत्र आभासमात्रं अतीते बुद्ध्यादि अतीतस्य अंतःकरण असंभिन्नस्य आभासः तत्र न भवितुमर्हति। अत एव उक्तं मूर्त्याभासेन शयितम्। दुग्धारणवादीनां तत्र मूर्त्याभास पुरा यद् मन्त्रशास्त्रोक्तम् आसीत् प्रणवादि हृल्लेखा परोवर्तः तत् अतीव व्युत्पन्नानां दीक्षितानां कृते तत्र उभयोः हृल्लेखा प्रणवयोः किं सङ्घाटेन कश्चित् बीजमन्त्रः निष्पद्यते। तस्य सर्वेश्वर बीज इत्यपि आगमशास्त्रे प्रसिद्धिः वर्तते। तस्य बीजमन्त्र बीजाक्षरस्य तत्र पुरा उल्लेखः जातः। इदानीं दुग्धार्णवादीनां स्वबुद्धावभासीति तत् शैदविग्रहस्य तथा अनवभासाद् आभासग्रहणं। दुग्धार्णं दुग्धाक्षीरोदकारणवनिकेत यशोधराय इत्यादि ध्यानश्लोक पठितेभ्यः यद्वा ध्यानश्लोके अत्र स्वबुद्ध्या अपि समुद्रादीनां यथा लौकिकान् ये रत्नाकरम् और लवणाम्बुधिः महासमुद्रम् अवलोक्य एवं एव क्षीरेण पूर्णं क्षीरसागरः दुग्धार्णवः भवति इति मनसा बुद्धौ अवभासः जायते, बुद्ध्यावभासः जायते। तत् शयितविग्रहस्य तु एवं दुग्धार्णवस्य क्षीरसागरस्य बुद्ध्यादिभिः मानसप्रत्यक्षम् अपि शक्यते, बुद्ध्यादौ अवभासः अपि शक्यते। किन्तु प्रणाम स्वामी जी। नारायण तत् शयितविग्रहस्य तथा अनवभासाद् आभासग्रहणम्। तत् शयितविग्रह तद्विश्वाधारः गगनसदृशं मेघवर्णं शुभांगं तत् ध्यानश्लोके पठितं विश्वस्य अवयवभूतेन विश्वाधारस्य चाक्षुषं मानसं शास्त्रप्रत्यक्षं वा कर्तुं न शक्यते। अतएव तत्र अनवभासग्रहणम्। अनवभासात् आभासग्रहणं तथा यद्वा तदर्थान्तर ऊहे दुग्धार्णवानन्दभोगयोः स्वेच्छामात्रविभातयोः विभावितयोः अधुना दर्शनं जातं न तद्वदमूर्तेः इति। दुग्धार्णवस्य दर्शनं जातं। त्रिदेवाः तत्र लौकिके आख्याने त्रिदेवाः क्षीरसागरस्य तटे गत्वा भगवन्तं ध्यायन्ति स्तुनुवन्ति। तत्र क्षीरसागरस्य दर्शनं जातम्। अनन्तभोगयोः अनन्तस्य अपि दर्शनं जातम्। अनन्तः तो अनंत प्रायशः भूमण्डलं सरसपायति यस्य मूर्ति तत्र चाक्षुषम् अनन्तस्यापि भवितुं न शक्नोति। तथापि ये वैज्ञानिकाः ये अन्तरिक्षयात्रिभिः यथा पृथिवी ततः अवलोक्यते लकीयसी एवमेव पृथिवी यस्याः फणेषु सहस्रफणेषु एकस्मिन् कस्मिंश्चित् फणे पृथिवी समारोपिता इत्यादिवत् ऊहितुं शक्यते। तत्र अनन्तभोगयोः स्वेच्छामात्रविभातयोः तो एतेषां दर्शनं तु शक्यते न तद्वत् मूर्तेः भगवतः अनन्तशायिनः मूर्तेः तद्वत् आभासः अर्थात् ग्रहणं न शक्यते। तो कथं भविष्यति? यमैवैष विवृणुते तनुं स्वाम्। यदि कृपया बुद्ध्यादिभास अत्र अग्रे वक्ष्यति। बुद्धिः नाम क्षीरार्णवः नाम शुद्धन्तःकरणः शुद्धबुद्धिः। तो तस्मिन् स्वात्मानं प्रतिबिम्बत्वेन निक्षिपति यदानीं भगवान् करुणया तदानीं भवति भगवतः दर्शनानि। अतएव पश्चात् स्वमूर्तिं विदर्शयित्य इति अभिधानम्। अत्र अभिप्रायानन्तरं वदन् अन्वयम् आचष्टे मूर्ति इत्यादिना मूर्तिर्माया निर्विशेष चिन्मात्रस्य मूर्तिप्रत्यक्षात् तस्या इति भावः। आसमन्तात् भासत यदुक्तम् ओम इत्यन्तरेण अत्र पश्य ह्यः अस्माभिः अधीतं साम्बपञ्चाशिकायाः कश्चित् श्लोकः आसीत्। तो अस्य आभासः प्रतिप्राणिशब्दः। यह प्रतिप्राणिशब्दः केवलं मुमुर्षोः यन्तरणदतनियतं यः प्रतिप्राणि शब्दः वाणी यस्मात् प्रसरिता तदनुमात्रः प्राणापानौ
ग्रसननिरतैः प्राप्यते ब्रह्मनाडी सारस्वेता उता भवतु परमादित्यमूर्ति छन्द आदित्यमूर्तिः तत्र इत आदित्य अपि यस् बहिः आदित्यः भवति लोके अन्तरिक्षे तथैव प्राणिनाम् अन्तःकरणावच्छिन्नान्तःकरणसाक्षितया अपि आदित्यः भवति तत् नादात्मकः स तु नादात्मकः भगवान् समेषामेव प्राणिजातानां हृदये प्रणव इति रूपेण नदति स्वरसतोऽपि नदति तर्हि एव द्विप्रकारः प्रणवः वर्तते एकः अवदः अपरः सवदः अवदः भवति यस्य प्रणवस्य उच्चारणं कण्ठतालु इत्यादि प्रयत्न इत्यादीनां विना एव स्वरसतोऽपि यस्य उच्चारणं भवति सर्वेषां प्राणिनां हृदये अन्तःकरण तत्र किं भवति नादात्मना अनाहतनादरूपेण स भवति अवदः प्रणवः अवदः नाम यस्य उच्चारणं न भवति किन्तु सदैव नदति एव द्वितीयः भवति सवदः तत्र अकारस्य कण्ठ्यम् उकारस्य कण्ठ्यम् उकारस्य अपि कण्ठ्यम् एव भवति उकारः अपि कण्ठ्यः मकारः औष्ठ्यः मात्रा अर्धेन्दुः तत्र अनुनासिकः नादः अकारः कण्ठ्यः उकारः अपि कण्ठ्यः भवति उकारः किं भवति कण्ठ्यौष्ठ्यम् औष्ठ्यम् अकार उकार मकारः भवति औष्ठ्यम् और अर्धेन्दुः भवति नादात्मकः तो एवं प्रणवात्मनः एवं भवति सवदः प्रणवः यह वक्तुं शक्यते गायत्र्या उपस्थाने तस्याः उपस्थानं बृहदारण्यके तस्याः उपस्थानं गायत्री एकवदी द्विवदी त्रिवदी चतुष्पदी अपद्यसे नहीं बद्यसे त्रिपदी भवति प्रसिद्धा गायत्री चतुष्पदी भवति गोपनीया तस्मिन्नेकं पदम् आगच्छति परो रजसे असौ अधः ओम् असौ अवदः ओम् अवद ओम् अवदः ओंकारः अत्र ओमिति अन्तर्निर्णितम् इत्यादिना विग्रहभूता शब्दादिविभक्तत्वाद् गायत्राणदहनात् अत्र गायको प्रणवस्य अपि गायत्र्याः सारभूतत्वात् वेदसारभूतत्वात् गायत्र्याः वेदमात्रत्वं वेदस्य सारभूतत्वात् व्याहृत्यवयवपुरुषः भवति गायत्र्याः अपि प्रतिपाद्यः और व्याहृत्यवयवः आदित्यमण्डलावच्छिन्नः पुरुषः तस्य भवति प्रणवः ओंकारः भङ्ग्या ओंकारस्य अपि गायत्री इत्येव अभिधानम् अत्र कृतं गायकत्राणकथनात् गायकत्राणकथना गायन्तं त्रायतीति गायत्री त्वं तथा स्मृता ब्रह्मादयः सूक्तिभिः स्तुतिभिः स्तोत्रत्वात् तेषां त्राणं च तदीयसर्गादि कृत्य उपदेशः तद्व्यामोहित साहाय्यकाचरणम् देवता चेति विश्व तत्र गायत्रिता देवी गायत्री प्रणवस्य देवी गायत्री छन्दः वर्तते तत्रापि गायत्री इति पदेन गायकत्राणकथनं यः सूक्तिभिः स्तुतिभिः गायनं कुर्वन्ति भगवतः महिमानं ये वर्णयन्ति निरूपयन्ति तेषां त्राणं कुर्वन्ति सर्गाधिकृत्य उपदेशात् व्यामोहेन तान् तारयति अतएव गायत्री देवता चेति विश्वस्य इति सर्वेश्वराभिधानात् इति भावः अत्र आपाततः सर्वेश्वराभिधानात् ओम बीजं ह्रीं शक्तिः मूर्तिसम्बन्धत्वेन मूर्तिः शक्तिबीजमेव इदानीम् आगतः मूर्तिः शक्तिबीजम् इह वैष्णव एव पीठन्यासः वैष्णवपीठे ये वैष्णव प्रस्तावे वैष्णवपीठः अर्थात वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध और तस्याभ्यन्तरे हम यम रम लंग वंग इति तस्मादात्मनाकाशः सम्भूता आकाशाद् वायु वायुरग्नि अग्निरापः अभ्यः पृथ्वी अभ्यः पृथिवी इत्यादि क्रमेण तत्र हम यंग रंग लंग इत्यस्यैव वैष्णवपीठ इति नाम भवति स्कन्दपुराणे
अस्य प्रणवकल्पे अस्य वैष्णवपीठस्य निर्माणविधिः वर्तते। येषां त्रिकोणम् एतेषां बीजमन्त्राणि पीठादिकं यस्य तद्भवति वैष्णवपीठः। तो प्रणवस्य अपि और भङ्ग्या अत्र ह्रील्लेखा प्रणव इति उभयोः यत् सर्वेश्वर मन्त्रम् इति नाम भवति, तस्य सर्वेश्वर मन्त्रस्य अपि पीठः वैष्णवपीठ एव भवति। सामान्य पटलोक्तन्यासः सर्वत्र कार्यः। आवरणैः स्त्रीं सामान्यपटलोक्त अत्र द्विप्रकारा उपरि यत् प्रोक्तं विवरणकारेण तत्र तु ह्रां ह्रीं रूं ह्रैं ह्रौं ह्रः इत्यनेन एव न्यासः भवति। सावरणैः त्रिभिः मदिभिः इन्द्रादिभिश्च पूजः। त्रिभिः इन्द्रादिभिश्च प्रथमे प्रणवस्य, तदनन्तरम् एतेषां तु ब्रह्मादीनां, तदनन्तरम् इन्द्राग्नियमनिरति इत्यादीनां, तदनन्तरम् येषाम् आयुधानां पूजनं क्रियते। ब्रह्मादीनामपि एवम् अङ्गमुख्यं। ध्यानपूजे तु स्थावरे स्वावसरे भविष्यत। अग्रे यद् वक्ष्यमाण ध्यानपूजा इत्यादिकं अग्रे वक्ष्यति। तस्य चेति यथाशुतस्य तावदर्थः स च स्पष्ट एव इत्यर्थः। तत्र लहर्यस्तरङ्गाः। अत्र प्रसङ्गः किं वर्तते? पितृदेवाः क्षीरसागरस्य तटं प्राप्नुवन्ति। तत्र तस्य लहर्याः स कीदृशः क्षीरसागरः अस्य निरूपणं क्रियते। आदौ अस्य साधारणतया अर्थात् तदनन्तरम् अस्य क्षीरसागरस्य भोविवर्जी जी रामचरण ये मूल ग्रन्थः वर्तते प्रकरणसारतन्त्रम्। PDF माध्यमेन वर्तते, मम ग्रन्थः प्रकोष्ठे वर्तते। भगवता स्वमूर्तिधमूर्त्याभासेन दुग्धाब्धौ जशशङ्खसमाकुले मरुतसङ्घट्टनोत्कीर्णालहरी कणशीतले झषा भवन्ति तिमिङ्गलादयः मत्स्याः शङ्खाः क्रौञ्च इत्यादयः। एतेभ्यः समाकुले और दुग्धाब्धौ मरुतसङ्घट्टनोत्कीर्णलहरी कणशीतलैः। तत् क्षीरसागरं आदौ निरूपयति। झषशङ्खशब्दाभ्यां झषः भवति क्रियाशक्तिः, शङ्खः ज्ञानशक्तिः। ब्रह्मोपलक्षणभूते साम्येन लक्ष्यते। स्वच्छत्वगम्भीरत्व गुणयोगाद् दुग्धादिशब्दोदित त्रिमूर्तिबुद्धौ अवभासिनः शयितम्। त्रिमूर्तीनां बुद्धौ अवभासितं शयितम् अर्थात् तत्र बुद्धिबुद्ध्यौ शुद्धबुद्धौ दुग्धाब्दिशब्द उदित त्रिमूर्तिबुद्धौ अवभासिनः शयितम्। इभ्यः स्वबुद्धौ भगवतः दर्शनं कृतौ। आभासस्य द्वारत्वं तृतीयार्थम्। तस्य तद्बुद्धौ सद्भावे गमगम्माः झषा। झषशङ्खशब्दाभ्यां क्रियाज्ञानशक्ति ब्रह्मोपलक्षणभूते शोभकत्वसाम्येन लक्ष्यते। झषः मत्स्यादीनि भवन्ति क्रियाशक्तिः और शङ्खः भवति ज्ञानशक्तिः। तस्य तत्र सद्भावे तत्स्वरूपलक्षणं लक्षणभूत सुखादि अभिव्यक्तिहेतुन्तरं माह मरुदिति। मरुदो अन्तर्यामिणः प्रेरणेन उद्भूताः। मरुतः अन्तर्यामिणः प्रेरणेन उद्भूताः सुखव्यञ्जितचित्तवृत्तयो लहर्याः। तस्मिन्नपो मातरिष्वाददात्। तो तत्र तस्य लहर्याः वायुः तेभ्यः प्राणेन उद्भूताः सुखव्यञ्जिता चित्तवृत्तयः। सुखव्यञ्जिता चित्तवृत्तयः तद् प्रकारा सुखानुशयी और रागः, दुःखानुशयी द्वेषः। तत्र सुखानुशयी चित्तवृत्तयः भगवतः तत्र परमानंद स्वरूपत्वात् निर्दिशयानंद रूपत्वात् सुखव्यञ्जिता चित्तवृत्तयः ता एव तत्र लहर्यः। तासु व्यक्तैः सुखलवैः निस्ताप।
तत्र निस्ताप तापानां त्रिविधतापानाम् आध्यात्मिकादि भौतिकादि तापानाम् अभावः। प्रयोगं दीपिकायां ब्रह्मादिषु प्रतिबिंबं प्राधान्यतो गृह्यते, सर्वेश्वरे बिंबं इह प्राधान्यतो गृह्यते, कृत्स्नार्थ प्रतिवचन योग्यतो उपपत्ते, एवंच अजमव्यक्त रूपम् इति साहं मया एव च एतत् सर्वम् उपपन्नं भवति। ब्रह्मादिषु प्रतिबिंबं प्राधान्यतो गृह्यते, अभिमतार्थ प्रश्न योग्यतो उपपत्तेः। किंच एवं परब्रह्म साक्षी सर्वेश्वरादि गुरुक्रमोऽपि इह सूचितो भवति। एतावता ब्रह्मादिषु प्रतिबिंबितं प्राधानस्य ग्रहणं भवति। किंच भंग्या परब्रह्म साक्षी सर्वेश्वरादि गुरुक्रमोऽपि इह सूचितो भवति। तत्र सर्वेश्वरः अत्र तस्यापि गुरुक्रमः इह सूचितो भवति। आभासिनः शयन इति तस्य चैतन्यस्य अयमाभासः स आभासो साक्षिरूपः सर्वेश्वरः। कृष्णेऽपि माया तत्कार्ये तदधिष्ठानतया तत्साक्षितया च व्याप्तस्य साधकबुद्धौ तद्दर्शनयोग्यता अभिव्यक्तिरेव शयनम्। अत्र शयनं शींगशयने इति इत्यस्मात् कृष्णेऽपि माया तत्कार्ये तदधिष्ठानतया तत्साक्षितया च व्याप्तस्य साधकबुद्धौ तद्दर्शनयोग्यता अभिव्यक्तिरेव शयनम्। अत्र शयनं नाम तत्र फणासहस्ररचिते नागपर्यङ्गभूषिते यः शेते योगमास्थाय तस्मै निद्रात्मने नमः ईदृशः शयनम् अत्र नाभिप्रेतं। शयनं भवति साधकबुद्धौ तद्दर्शनयोग्यतया अभिव्यक्ति एव शयनम्। तो आदौ साधकबुद्धिं संस्कार्य तत्र बुद्धिं यत् प्रत्यगात्मनः प्रतिबिम्बधारणयोग्यता यदानीं शुद्धस्य अन्तःकरणस्य उत्पद्यते जायेत तदानीं भवति तस्य शयनं। तस्मिन् शेते द्वारम् इति द्वारत्वम् आभासे प्रतिबिम्बसम्भवात् प्रतिबिम्बस्य बिम्बतो अनन्यत्वात् इति भावः। प्रतिबिम्बः बिम्बस्य प्रतिबिम्बयोः भेदः न भवति। अत एव बुद्धौ यत्र शङ्का क्रियते अनेन ननु बुद्धौ साक्षी चिद्रूपावभासे किमाभासेन आभासे प्रतिबिम्बः सम्भवति, प्रतिबिम्बस्य बिम्बात् भेदः नास्ति, अनन्यत्वं वर्तते। किन्तु अत्र शङ्का क्रियते बुद्धौ साक्ष्यचिद्रूपावभासे किम् आभासेन। साक्षी चिद्रूपेण बुद्धौ अवभासनं भवत्येव। तो आभास इति अवभासे किम् आभासेन तस्य आभास अवभास आभासयोः कश्चित् भेदः वर्तते। किम् आभासेन तत्र आभास इति अनेन किं प्रयोजनं ब्रह्मविद्या अधिरूढा सति इति। सर्वेश्वर अवभासो हि इह वाच्यो न साक्षी चिन्मात्र अवभासः। साक्षिणः चिन्मात्रस्य पुनः बुद्ध्यादौ अवभासः तो नास्ति युक्तिसङ्गतम्। अतएव तत्र सर्वेश्वरस्य एव अवभासः भवति। तो किम् अवभासेन इति यद्भवता पृष्टं तस्य उत्तरे साक्षिणः एव तत्र चिन्मात्र साक्षिणः सर्वेश्वरस्य आभासः न तु साक्षिणः चिन्मात्रस्य। यद्वा ब्रह्मादीनाम् आभासः यष्टयः सर्वेषाम् आभासः तेषां समष्टिः। गुणसाम्योपाधित्वात् सर्वेश्वरेण स्वव्यक्त्या भासानां समष्ट्याभासाकारेण अवभासनम् इहाभिप्रेतम्। अवभासनम् अत यदवा अस्य अर्थान्तरे अपरापि एका युक्तिः दीयते कि ब्रह्मादीनाम् आभासः व्यष्टयः सर्वेषाम् आभासः समष्टिः। गुणसाम्योपाधित्वात् सर्वेश्वरः तत्र सर्वेश्वरे गुणसाम्यत्वं ब्रह्मादिषु गुणानां गुणेषु गुणसाम्ये क्षोभे सति ब्रह्मादीनां स्थितिर्भवति।
सर्वेश्वरेण स्वव्यक्त्याभासकानां स्वसमष्ट्याभासाकारेण अवभासनम् इह अभिप्रेतम्। अवभासानां स्वसमष्ट्याभासकारे स्वसमष्ट्यावभासकारं तत्र भवति येषां सर्वेश्वरस्य व्यष्ट्यावभासः ब्रह्मादिनां तेन अवभासनम् इह अभिप्रेतम्। अवभासाकारेण अत्र अवभासनम् इति पदं पदस्य द्वितीयो अर्थान्तर ऊह एवं भवति। सकलमन्त्रन्यासजपयोगानामपि इयमेव स्थितिः। यत्र केवलम् एतेषामेव सर्वेश्वरमन्त्रे एव नहि सर्वेषामेव मन्त्राणां न्यास जप योग इत्यादिषु एवं विधा एव स्थितिः भवति। विवेकज्ञानफलं कीदृशी किञ्च साधकानां निजसमष्टिभूतपरदेवता अवबोध प्रक्रिया अपि इह प्रतिपाद्यते। यदात्र क्षीरसागरे त्रिदेवानां गमनं सर्वेश्वराणां तत्र आभास अवभास इत्यादि रीत्या व्यष्टिसमष्टि आभास अवभास इत्यादीनां साधकबुद्धौ तस्य तत्र प्रतिबिम्बस्य अवभासयोग्यता उत्पादनादिकम् एव शयनं भवति इत्यादि रीत्या अत्र अस्य केवलम् अत्र आख्यानस्य एव तत्र प्रयोजनं नास्ति, किन्तु अत्र साधकानां निजसमष्टिभूत परदेवता अवबोधनक्रिया अपि इह प्रतिपाद्यते। किन्तु अत्र गोपनीयत्वात् अस्मिन् निगूढं वर्तते। तत्र एवं विधः अत्र यद् निगूढोऽभिप्रायः तद्गुरुमुखादेव सम्प्रदायक्रमात् अवगम्यते। अत्र केशवेन अथवा अस्य अटलानंद सरस्वती महाभागेन अस्य ये एवं विधाः साधकानां निजसमष्टिभूतपरदेवतायाः अवबोधप्रक्रिया अस्मिन् निगृहीता वर्तते इति प्रोक्तं। तस्य विवरणम् अग्रे क्रियते। विवेकज्ञानफलं संसारमान्द्यम् इत्यादि अविधानात् चेतत् एतद् अवगम। विवेकज्ञानफलं संसारमान्द्यं संसारस्य आत्यन्तिकी मान्द्यं नाम संसारे मिथ्यात्व प्रतीति मिथ्यात्व निश्चयदार्ढ्यम् न तु अप्रतीतिः। विवेकज्ञानेन संसारस्य प्रतीतिः न बाध्यते। संसारे प्रतीयमाने मिथ्यात्वनिश्चयः दृढायते विवेकज्ञानेन। एवं च ब्रह्मोपलक्षणभूतज्ञानक्रियाशक्तिसमाकुलादादि सर्वम् उपपन्नं भवति। ननु मायायां तावदे एतद् आभासे न शयनबुद्धौ यद्भवता प्रोक्तं साधकबुद्धौ यत्तस्य प्रतिबिम्बन अवभासन योग्यता एव शयनं शेते तत् मायायां एतदाभासे आभासः किन्तु मायायां भवति। न शयनबुद्धौ नैष दोषः। शयनबुद्धौ अभासः न भवति इति आशङ्कायां तस्य उच्यते नैष दोषः मायाया अपि बुद्धौ एव अवभासात् तस्य तद्बुद्धौ इति शयनं यत् ततो स्वतो अभिव्यक्तिमात्रम्। बुद्धौ मायाया बुद्धौ एव अवभास एव शयनम् इति यत् तस्माभिः प्रोक्तं तत् मायाया अपि बुद्धौ एव अवभासनं भवति। अतएव तद्बुद्धौ अत्र बुद्धौ नाम ये भगवतः अनुग्रहेण परिष्कृतायां यदा उपनिषत्सु वर्तते मनसे वेदमाप्तव्यं नेहना नास्ति किञ्चन। मनसैव इदमाप्तव्यम् ईदृशेन मनसा गुरुशास्त्रसंस्कृतेन मनसा गुरुशास्त्रसज्जनसम्पर्कसंस्कृतेन मनसा इदं वाप्तव्यम्। इह अपि अंतःकरण भगवतः अनुग्रहेण शुद्धान्तःकरणेन एवं यत्र शुद्धान्तःकरणे यद् भगवतः अवभासनयोग्यता भवति तस्य नाम भवति शयनं क्षीरसागरे शयनं। तत्र मायायाः अपि बुद्धौ एव भासनं तद् बुद्धौ इति अस्य बुद्धौ शयनं विह सतो अभिव्यक्तिमात्रम्। ततो विवेकतो अभिव्यक्तिविशेषः तथा तथा अन्तः तत्दर्शनम् इत्येवं विधम् अभिप्रेयते।
ततो विवेकतो अभिव्यक्तिविशेषः। तत्र विवेकतो अभिव्यक्तिविशेषः कथं? यत्र विवेके विवेकज्ञानेन संसारमाद्यं भवति। यदबोधादिदं भाति, यदबोधादिदं भाति, यद्बोधाद् विनिवर्तते। विवेकेन, विवेकः अत्र आत्मनः नित्यत्वम्, आत्मव्यति ब्रह्मव्यतिरिक्तानां अनित्यत्वम् एव अत्र विवेकः। विवेकज्ञानफलं संसारमाद्यं। तो अन्यत्र केचित्सु सम्प्रदायेषु रामचन्द्रमहाभागः विवेकः भवति भक्ष्याभक्ष्यविवेकः। सत्यमाचार्य तत्र विवेकः विचिर पृथक् भावे इत्यस्मात् विवेकः पदं प्राप्यते। विवेकः नाम अनात्मभ्यः इदङ्कारास्पदं विविच्य यज्ञानं भवति तस्य नाम विवेकः। तेन संसारमान्द्यम् अर्थात् संसारे सत्यत्वप्रमः तेन शिथिलं भवति। एकान्ततः प्रतीतिः तु न भवति। भवति वा? आचार्य स्वरूपतः विद्यमानत्वात् अप्रतीतेः प्रश्न एव नास्ति। स्फुरत्ताया सर्वदैव विद्यमानत्वात् अप्रतीतिः कदा भविष्यति? सर्वदैव प्रतीतिः। अत एव सत्यत्ववादिनोऽपि स्वनिष्ठां तत्र लेभिरे। इदं सर्वं सत्यमेव सर्वदैव प्रतीयमानत्वात् वर्तमानत्वेन भासमानत्वात् सर्वं सत्यमिति। मायाया अपि अच्छा यस्य शङ्काया नैष दोषः इति कृत्वा समाधानं जातं। मरुतो अन्तर्यामिण इति अवस्थाभेदात् भेदात् तथा निर्देशः। तो अन्तर्यामी तदैक्षत अथवा अन्तर्यामिण यः पृथिवीं वेद यः पृथिवीं जानाति यं पृथिवी न वेद इत्यादि रीत्या अन्तर्यामितया प्रविष्टः तत्र वायोः प्राणस्य कार्याणि यद्भवन्ति यानि भवन्ति चलन आकुञ्चन धावन प्रसारण उत्क्षेप अपक्षेपनादि व्यापारान् अपि नियमयति। यद्वा अन्तर्यामितया प्रविष्टः वायोः सर्वव्यापकत्वात् वायोः सर्वव्यापकत्वादि व्यापारेषु वायुं नियोजयति। वायुः यत्र प्राणस्य उपलक्षणम्। मरुतो अन्तर्यामिण इति अवस्थाभेदात् तथा निर्देशः। अन्तर्यामी एव अर्थात् मरुत्तत्वावच्छिन्नः वायुतत्वावच्छिन्नः अन्तर्यामिणः तत्र ईदृशी तत् अवस्थान्तरं भवति। प्रचारप्रकारैः किरणपदविवरणं प्रशान्तसंसारोदयः। तत्र ये लहरीणां यत्र वर्णनम् आसीत् पूर्णचन्द्रकरामर्ष प्रतिक्षुब्धजलाशय अत्र मरुत्सङ्घट्टन उत्कीर्ण लहरीकणशीतले। मरुत् अर्थात् अन्तर्यामी इति लिखितम् और तस्य सङ्घट्ट मरुत् इत्यस्य सङ्घाटः आभासः तेन उत्कीर्णलहरीकणशीतले तेन लहर्याः उत्कीर्यन्ते। लहर्याः उत्कीर्णलहरीकणशीतले सीकराः मरुत्संसर्गेण जले या लहर्याः समुत्पद्यन्ते ताः शीतलाः तासां शीतलत्वम् अर्थात् त्रिविधतापेभ्यः परित्राण स्वभावः भवति। प्रशान्तसंसारोदय विवेकक्रमस्य परदेवतातमैकत्वपरतन्त्वात् पर्यन्तत्वादिति भावः। परमानन्दकार इति पूर्णचन्द्रकर-पदविवरणम्। जलविषया इति लडयोर्विशेषः। लडयोरविशेषः लडयोरविशेष जलविषया जडविषया। लकारडकार्यो अविशेषे सति जडविषया जलविषया संसारदशा अभिप्रायमेतत्। अनन्तभोगेत्येतत् इह दुग्धाब्धिविशेषणम्। अनन्तभोगविमले फणायुतविराजिते शयितं शार्ङ्गिणं शौरी पदमभुवस्तथा। अनन्ताकाराः चित्तवृत्तयः समाधिवृत्तिरियमुक्ता। अनन्तभोग इत्येतदिह दुग्धाब्धिविशेषणम्।
तत्र प्रयत्नशैथिल्य अनन्तसमापत्तिभ्याम् इति आसनजय उपाये महर्षि पतञ्जलिना अपि अनन्तभोग इत्येतदिह दुग्धाब्धिविशेषणम्। अनन्तभोग इति अनेन मतान्तरे यद् अनन्तफणासहस्ररचिते नागपर्यङ्कभूषिते यः शेते योगमास्ताय तस्मै निद्रात्मने नमः फणासहस्रवतः भगवतः अनन्तस्य केचन पृथक्तया उल्लेखं नापीच्छन्ति। यद्वा उभयोः समुद्रसायिनः भगवतः अनन्तस्य च अनन्तशय्यायाः च तत्र शयनाधिष्ठानसामान्यात् एकस्मिन्नेव अधिकरणे सर्वस्य ग्रहणं क्रियते। अनन्ताकाराश्चित्तवृत्तयः समाधिवृत्तिरियं मुक्ता। चित्तवृत्तीनाम् आनन्त्यात् तत्र चित्तपञ्चतय्या एव न भवन्ति। वृत्तयः पञ्चतय्या कृष्टाकृष्टाष्ट इति तत्तु केवलं निरोधसौकर्याय एव पञ्चविधा विभक्ताः सन्ति चित्तवृत्तयः। वस्तुतस्तु अनन्ता एव। अनन्ताकाराः चित्तवृत्तयः समाधिवृत्तै इयं मुक्ताः। तत्र येषां समाधानम् अनन्ते सर्वेषामेव वृत्तीनां समावेशः जायते। यदुक्तं ब्रह्मविद्याधिरूढा सती तस्याः सजातीयप्रत्ययप्रवाहरूपत्वात् पुनः पुनराविर्भावसम्भवः। ब्रह्मविद्या भवति सजातीय द्विप्रकारा भवति। प्रज्ञां कुर्वीत ब्राह्मणः पञ्चदशीकारमते प्रज्ञां कुर्वीत ब्राह्मणः। तत्र प्रज्ञा नाम भवति सजातीयप्रवाह, सजातीयप्रत्ययप्रवाह, विजातीयप्रत्यय निषेधः। विजातीयतिरस्कारः सजातीयप्रवाहः भवति प्रज्ञा। तो तस्मिन् यदि सा एव चित्त समाधिवृत्तिः सा अनन्ता सा एव समाधिवृत्तिः ब्रह्मविद्याधिरूढा भवति। ब्रह्मविद्याधिरूढा ब्रह्मात्मैक्य प्रतिपादयित्री यत् याज्ञन्तर् वेदान्तशास्त्रेषु चर्वमनोवृत्ति इति नामधेयः। अखंड महावाक्यार्थाकारा वृत्तिः भवति ब्रह्मविद्याधिरूढा वृत्तिः सा एव सजातीय प्रत्यय प्रवाह रूपत्वात् पुनः पुनराविर्भावसम्भवः। तत्र अस्याः यावत् वृत्ति अवच्छिन्नं यावत् वृत्तिविशेष्यत्वभावना क्रियते तावत्तु तस्य वृत्तेः पुनः किं भवति प्रवाहरूपत्वात् पुनः पुनः आविर्भावः भवति। इदानीं अन्तः यदानीं वृत्त्य अविशेष्यत्वभावना भवति तदानीं पुनः कस्य प्ररोहः आविर्भावः न भवति। अतएव शार्ङ्गिशब्दो मूर्तिपक्षे एतावता सजातीय प्रवाह प्रत्यय प्रवाह रूपः अर्यतम् योगोऽपि ये स्वामीगण पुनः पुनराविर्भावसम्भवः। सजातीय प्रत्यय प्रवाह रूपत्वात् पुनः यावती वारं पुनः प्रत्यय तत्र प्रपञ्चेन अन्याभिः वृत्तिभिः अनन्ताकार चित्तवृत्तययुक्तं समाधिवृत्ति ब्रह्मविद्याधिरूढा समाधिवृत्त्या अन्यासामपि वृत्तीनां बाधः भवति। कथं भवति यतः कतकरेणुः जले यत्किमपि धूलि इत्यादिकं भवति तान् निरस्य पुनः स्वयमपि तत्र स्वयमपि तस्य निरसनं भवति। स्वयमपि स तत्र तलं प्राप्नोति, जलं च स्वच्छं भवति। एवमेव ब्रह्मविद्याधिरूढा ब्रह्मविद्या ब्रह्माकारवृत्तिः अन्यासां सर्वेषामेव वृत्तीनां बाधं करोति। तस्याः सजातीयप्रवाह तस्याः ब्रह्मविद्याधिरूढायाः समाधिवृत्तेः प्रत्ययप्रवाहरूपत्वात् पुनः आविर्भावसम्भवः। अतएव प्रोक्तम् अनन्ताकाराश्चित्तवृत्तयः। संस्कारवशात् एकस्मिन् एकवारेणैव तर्ह्येव ये निदिध्यासनं ये साक्षात् श्रवणेनैव ये महावाक्यार्थम् अधिगन्तुं न शक्नुवन्ति तेषां कृते श्रुत्यनुकूलतर्कः प्रशस्यते। ये श्रुति अनुकूलतर्के उपनिषत् युक्त्या अपि स्वात्माभेदेन अधिगन्तुं न शक्नुवन्ति तेषां कृते निदिध्यासनम् अपेक्षते। ये निदिध्यासूनां समाधिवृत्तिः ब्रह्मविद्याधिरूढा समाधिवृत्तिः सजातीयप्रत्ययप्रवाहरूपा
पुनः पुनः आविर्भवति कथं यतो हि विजातीयप्रवाहः विजातीयप्रत्ययप्रवाहरूपा वृत्तिः विजातीयप्रवाहरूपा वृत्तिः पुनः पुनः तिरस्क्रियते कथं तिरस्क्रियते अस्य सजातीय प्रत्ययस्य प्रवाहेन तो एवं अस्य सजातीय प्रत्यय प्रवाह रूप वृत्तेः पुनः पुनराविर्भावः न भवति अत एव वृत्तीनाम् अनन्ताकारे कारत्वे सति अपि समाधिवृत्तिरेव इह अनन्तभोग इत्यादिभ्यः पदेभ्यः अभिप्रेता शार्ङ्गी शब्दो मूर्तिपक्षे शार्ङ्गगदादि आयुधयोगाभिप्रायः तत्र शार्ङ्ग शब्दस्य एकस्तु सामान्यः साधारणो अर्थः भवति शार्ङ्गी शब्दः मूर्तिपक्षे शार्ङ्गपाणिर्गदायुधः शार्ङ्ग ये धनुः पाणि शार्ङ्गनाम गदा शार्ङ्गगदादि आयुध शङ्खचक्रगदा पदव तत्र शार्ङ्गधनुः और इषुः इत्यादि हस्तः षड्भुजा और अष्टभुज इति पक्षे शार्ङ्गी शब्दः शार्ङ्गगदादि आयुध योगाभिप्रायः इह तु मायायोगाभिप्रायः अत्र शार्ङ्गी शब्देन मायायाः अभिप्रायः तत्र अभिव्यक्तौ सर्वतो व्याप्तस्य एकरूपस्य अपि सत् इति भावः मायायोगाभिप्रायः मायावच्छिन्नः यद्वा मायाशबलितः भगवान् ब्रह्म शबलितः एव ब्रह्म भवति ये शार्ङ्गी इत्यादि लक्षणोपेतः शरणाद रमणाद गमनात् माया शार्ङ्गा तद्वाञ्छा शार्ङ्गी अत्र शार्ङ्गी इत्यस्य व्योत्पत्तिको अर्थः अत्र भवति शरणात् सामान्यकारणात् चिदाश्रयात् शरणात् सामान्यकारणादिरूपेण चिदाश्रया सामान्य कारण आदि नाम सामान्य कारण स्थूल सूक्ष्म इत्यादि रूपेण चिदाश्रयावस्थानं भवति शरणं तद्रूपात् शरणात् यथा चिद्रूप हिंसा मोहनम् अनुक्तमारणादि विषय भोगसमर्पणं गमनात् गकारेण शार्ङ्ग इति शकारेण शरणं गमनात् गमनेन गमनं चिद्रूप हिंसा मोहनं हिंसा मोहन मुक्त मरणादि विषय भोगसमर्पणं और गमनात् स्वाधिकारी विरतौ निवृत्ति स्वाधिकार विरतौ निवृत्तिः इति भवति शार्ङ्ग इत्यस्य सांप्रदायिको अर्थः शकार रकार गकार शकार गकार रकार सामान्य कारणादि रूपेण चिदाश्रयत्वावस्थानम् और चिद्रूप हिंसा मोहनम मुक्त मरणादि विषय भोग समर्पणम गकारः गमनात् गकारः और स्वाधिकार विरतौ इदानीं स्वाधिकारः ये ब्रह्मादीनां स्वाधिकारात् इदानीं निवृत्तिर्भवति तद्भवति निवृत्तिः तेषु श्रव इति वेद वेद प्रथितिरुक्ता श्रवः उपमश्रवः श्रव इति पदेन वेदे यस्य प्रथा अर्थात यस्य निरूपणं वर्णनं वर्तते तस्य नाम श्रव विस्तीर्णकीर्तिर्वा उपमश्रवस्तवम् विस्तीर्णकीर्तिः यस्य लोके प्रसिद्धिः यस्य सूक्तादिभिः वैदिकैः आगमिकैः पौराणिकैः सूक्तादिभिः यस्य बहु यशः लोके प्रत्यते स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रविश्यति अनुरज्यते च ओ बहुविधि श्लोका कंठस्थं कृतं ये सामितर्णः संपूर्णं स्थाने नहीं स्थाने ऋषिकेश तव अस्मिन्नेव प्रपञ्चसारे अस्माभिरधीतं न वा ये सामितर्णः स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रविश्यति अनुरज्यते रज्जते ताल वितानि पौद्रवन्ति पर क्योंकि वितानि पौद्रवन्ति सर्वे नमस्यन्ति सिद्धसङ्घाः भगवतः कीर्तिः लोके प्रथिता अतएव श्रवः श्रवः नाम बहु श्रूयते यस्य महिमानं सर्वो जनाः वर्णयन्ति जनैः अन्येभ्यश्च श्रूयते स भवति श्रवः सूक्तिभिः अत्र किं क्रियते शार्ङ्ग इत्यस्य अर्थस्य
अस्य नैरुक्तिको अर्थः अत्र प्रतिपाद्यते। शैतं व्याख्यातं शार्ङ्गिणं, शार्ङ्गी इति व्याख्यातं, शार्ङ्गी शरणाद् रमणाद् गमनात्। ये विवरणकार मते शरणं भवति यस्मिन् सर्वो जनाः यस्य शरणं भवति, और यस्य शरणागतिः भवति सर्वेभ्यः प्रपत्तिः क्रियते तस्य नाम भवति शरणम्। और रमणं यस्मिन् सर्वो जनाः रमते, रामः रमुक्रीडायां, तत्र रमणात् अपि और गमनात्, ये सर्वेषां या आत्यन्तिकी गतिः भवति तस्य नाम शार्ङ्गी। ईदृशं भगवन्तं प्राप्य अत्र सर्वेश्वरप्रणवानां तदङ्गानामपि ग्रहणं भवति। सर्वेश्वरस्य, सर्वेश्वर हकार रकार अर्थ एकः सर्वेश्वरः, तत्र हकार ह्रील्लेगा प्रणवयोः संघट्टेन भवति सर्वेश्वरः, अत्र प्रणवः पृथक् वर्तते। तो सर्वेश्वरी प्रणवः भवत्येव, किन्तु अत्र द्वितीयः प्रणवः इति पदं केवलं प्रणवस्यैव अभिप्रायेण प्रोक्तम्। सर्वेश्वर प्रणवानां तदङ्गानामपि ग्रहणं व्यष्टिमन्त्रैरपि समष्ट्यात्मनि प्रत्ययो न्यासपूजादिषु प्रसिद्ध एव। व्यष्टिमन्त्रैरपि व्यष्टिमन्त्रेभ्यः समष्ट्यात्मनि प्रत्ययः भवति, अर्थात् अङ्गुल्यकराङ्गुल्यादिषु यः न्यासः क्रियते तेन सर्वव्यापकः परमात्मनः अपि अङ्गुल्यादिषु हृदयशिराशिखाकवचनेत्र अस्त्रादिषु न्यासः भवत्येव। यद्वा मासयन्त्रपटलभाविन्य एव ग्राह्यः, तत्र मासयन्त्रपटलभाविनी अग्रे तदिदमस्माभिः 12 राशीनाम् एकैकस्य मासस्य एकैकं यन्त्रम् आसीत्, तस्य पटलं, तत्र तस्य मन्त्रस्य उपासनादिकं कथं करणीयम् एतेषाम् अत्र स्तुतिभिः श्रवः इत्यनेन अस्य सूचनम्, अस्यैव तत्र संकेतः वर्तते। स्वमूर्तिं च व्यदर्शयत् इति निष्कलविषये। यदि निष्कलः स्वमयी धाम्ना स्वेन सदा निरस्तकुहकः, सदा निरस्तकुहकं सत्यं परं धीमहि। स्वेन धाम्ना निरस्तकुहकः या भगवान् निष्कलः स कस्यापि बोधगम्यः भवितुं न शक्नोति। अंतःकरण असंभिन्नत्वात् कर्णेन्द्रियेभ्यः तस्य ग्रहणं न भवति। तेषां प्रकाशकत्वेन यथा घटः स्वप्रकाशकं सूर्यादिकं न जानाति, एवमेव बुद्धीन्द्रियादीनि स्व प्रकाशकं सर्वेश्वरं न जानन्ति। तो तद्भवति एतावता निष्कलं। स्वमूर्तिं व्यदर्शयत् दर्शनम् अपरोक्षीकरणानुग्रहलक्षणम्। इदानीं भागवते भवता स्मर्यते, भगवान् श्रीहरिः ब्रह्माणं करग्रहणेन नीत्वा क्षीरसागरे नीत्वा और तत्र अस्य परमार्थस्य ये 7 श्लोक्याः भागवतस्य उपदेशं कृतवान्। तो अत्र सूक्तिभिः स्तुतिभिः च अपरोक्षीकृत देवतात्मतत्त्वः, तत्र भगवतः आत्मतत्त्वस्य अपरोक्षीकरणम् अपि भगवत अनुग्रहेणैव भवति। यमैवेषु वृणुते तनुं स्वां तैनैव लभ्यते एष आत्मा। तत्र गोस्वामी तुलसीदासश्चाह सो जानहि जेहु जेहि देहु जनाई, सो जानहि जेहि देव जनाई जान तुम्हें तुम्हें हो ही जाए। तो तत्र श्रूयताम्, अत्र गोस्वामी तुलसीदासः अपि अद्वैत संप्रदाय तत्र अद्वैत संप्रदायावलम्बी आसीत्। रज्जौ यथा हेर्भ्रमः, रज्जौ यथा हेर्भ्रमः यत्र स्वात्मा भेदेन अभ्युपगमः गोस्वामिना प्रतिपादितम्। सत्यवाचा स्वयं स्वपौरुषयत्नेन बिना तर्क प्रमाणाभ्यां ब्रह्मयो वेद सह स्वबौद्धि बुद्धि प्रयोजनेन शास्त्रान्येषां तर्केण मतिरापनेय। कथम् आपनेया? इदानीं भगवान् स्वयं स्वात्मानं ज्ञापयति।
तत्र तु ज्ञापयति भगवान् स्वयं स्वात्मानं ज्ञापयति। तो अनेन यदि भगवता पारमार्थिकः अद्वैतसम्बन्धः न स्यात् चेत् तो भगवत्तत्त्वस्य ज्ञानेन भगवद्भावं कथं प्राप्नुमः? जानतु तुमयि तुमयि होयि। तत्र चैत्रज्ञानेन मैत्रः मैत्रस्य किं प्रयोजनं? तो जानाति अर्थात जानत तुमयि स्वात्मा भेदेन भवन्तम् अभिगम्य अधिगम्य भवत् अर्थात भवद्रूपम् एव भवति। एष सूक्तिभिः स्तुतिभिरिति मन्त्रस्तुत्यादि प्रयोगस्य समाधिवृत्तिभिः सह तदपरोक्षी भाव अपकारित्वमुक्तम्। अपरोक्षीकृत फलदेवतात्मतत्व भवति दर्शनम्। आत्मानं स्वमूर्तिं व्यदर्शयत्। मूर्तिं दर्शयत् यदि यथा ऐन्द्रजालिकाः शैलूषाः सहसा अन्तर्ध्यानं तत्र प्रविलुप्यन्ते। योगसिद्धिः अपि भवति कस्मिंश्चित् संयमेन योगिनः कायः अदृश्यं भवति। तो योगिनः सप्तमे नादे नादस्य सप्तमी मात्रा भवति अकार उकार मकार नाद नादांत शक्तिः व्यापिनी समनी उन्मनी नादे योगिनः अशरीरिणः जायन्ते। सप्तमे नादे नादानुसन्धानस्य नादस्य सप्तम्यां कलायां कायः अदृश्यं भवति। केनापि तस्य शरीरं द्रष्टुं न शक्यते। पुनः यदानीं स अधोधा भूमिका स्वोदरति तदानीं तस्य पुनः दर्शनं भवति। तो एवं भगवान् स्वात्मानं किम् अपरोक्षीकृत स्वात्मानं न व्यदर्शयत्, किन्तु भक्तानाम् अनुग्रहाय निर्मल तत्र अन्तःकरण शुद्धान्तःकरणवतां त्रिदेवानां शुद्धान्तःकरणं शुद्धबुद्धिरेव क्षीरसागरः इति उपरि अवोचाम। तस्मिन् आभास्यत्वेन स्वात्मानं किञ्चित् आश्यानतां सगुणत्वं निर्गुणत्वं साकारत्वं वा प्राप्तवान्। साकारत्वं वा उरीकृतवान्। यह सूक्तिभिः स्तुतिभिरिति मन्त्रस्तुत्यादि प्रयोगस्य समाधिवृत्तिभिः सह तदपरोक्षी भावोपकारित्वम् उक्तम्। सूक्तिभिः स्तुतिभिः श्रवः इति पदेन स्तुत्यः स्तुतिः तत्र त्रिदेवताः अपि भगवन्तं स्तुन्वन्ति। तेन समाधिवृत्तीनां सह तस्य अपरोक्षी भावः जायते। और भगवान किं स्वात्मानं यदर्शयत् निष्कल विषये निष्कलः सन् स्वात्मानं सकलं रूपम् आसादितवान्। आत्मनः सकलं रूपम् आसाद्य ब्रह्मादीनां बुद्धीनां श्यमुषीणाम् अपि यः अबोधगम्यः तत्र घटेन किं भाति सहस्रजीवितिः ब्रह्मादीनां त्रिदेवानां बुद्ध्यादौ अपि महत्महता कष्टेन अवभास्यत्वं यस्य भगवतः वर्तते। तो तस्य केवलं छलछिद्रेणैव कश्चित् मूर्तिः प्रतिमां वा दृष्ट्वा दर्शयित्वा जनाः लब्धभगवत्साक्षात्कारः इति आत्मानं ज्ञापयितुं कथं शक्नुवन्ति? सह तदपरोक्षी भावोपकारित्वम् उक्तम्। तत्र भवतां मते अपरोक्षी भाव अपकारित्वं समीचीनं यद्वा अपरोक्षी भावोपकारित्वं वा? अपरोक्षी भावस्य तु उपकारित्वम् एव तावत् स्यात्। एवम् आचार्य। अत्र पंक्तिः वर्तते इह सूक्तिभिः स्तुतिभिः इति मन्त्रस्तुत्यादि प्रयोगस्य समाधिवृत्तिभिः सह तद अपरोक्षी भाव अपकारित्वम् उपकारित्वं भावोपकारित्वम् इति पदं मे समीचीनं प्रतीयते। सत्यं। भावोपकारित्वम् अपरोक्षी भावे समर्पकत्वम्। एवम्। उद्धसी उन्नतना इदानीम् एतावता भगवतः पारमार्थिकं स्वरूपं भगवतः यद् विग्रहः बुद्ध्यादौ त्रिदेवानामपि बुद्ध्यादौ अवभास्यत्वेन यः विग्रहः आसाद्यते सकलरूपं तस्य निरूपणं पारमार्थिकं रूपं विविधाय
इदानीं भगवतः मूर्तं रूपं तत्र मन्दमत्यानां तत्त्वदधिकारभेदेन मूर्तं रूपम् इदानीं प्रतिपाद्यते। तुष्टुरमनसो विष्टरशवसं विभुं सूक्तिभिस्तुतिभिप्रीतः समूर्तिं स व्यदर्शयत्। सूक्तिभिः समूर्तिं व्यदर्शयत्। तत्र ब्रह्मादयः यद्यपि अन्यानपेक्षया इमेपि सर्वज्ञा एव भवन्ति ब्रह्मादिषु, तो येषां स्तुतिभिः प्रीतः सन् भगवान् समूर्तिं व्यदर्शयत्। नीलोत्पलदलप्रख्यां नीलकुञ्चितमूर्धजाम् अष्टमी चन्द्रबिम्बाभ ललाट मायतभ्रुवम् रक्तारविन्दनयनां मुन्नसीमरुणाधरं मन्दस्मिताधरमुखीं लसनमरकटकुण्डलाम् कम्बुगिरीवां प्रतध्यन् सद्विसरद्भुजमण्डलाम् अनन्दरत्नप्रत्युपुतवलयाङ्गदमुद्रिकाम् भारतारावली राजतपृथुरो व्योममण्डलाम् कौस्तुभोद्भासितो रस्कां श्रीवत्सत्युतिदीपिकाम् लसत्तौदरिकाबन्ध भास्वरां संवृतोदरीं गम्भीरनाभीं विपुलजघनां पीतवाससं प्रसवृत्तोरुमा पूर्णजानुमण्डलबन्धुरां वृत्तजङ्घां गूढगुलुपां प्रपदाजितकच्छपां तनुदीर्घाङ्गुली भासोन्नखराजिविराजितां चक्रस्वस्तिक शङ्खाब्ज ध्वजाङ्कितपदद्वयाम् एवं भगवता स्वमूर्तिं व्यदर्शयत्। स्वमूर्तिं नाम कीदृशी मूर्तिं व्यदर्शयत्? उक्तलक्षणसम्पन्न इतर वक्ष्यमाणः अस्य मूर्तेः पारमार्थिकं रूपं दक्षिण अस्य तत्र ध्यानश्लोकस्य मन्त्रशास्त्रोक्तम् अर्थं श्वः अध्यस्यामः। उन्नति उन्नतनासि उन्नसि विसरणं प्रसरणम् औदरिकाबन्धम् उदरबन्ध एव राजयः पंक्तयः एषा इयं मूर्तिः मूर्तिवर्णनं तु सकलं मन्त्रमूर्तीनामपि एवं समुचितरूप आभोग प्रतिपत्त्यर्थम्। मंत्रमूर्ति भगवतः एका मंत्रमूर्तिर्भवति। मंत्रमूर्ति जनार्दन क्वचित् लिखितं शास्त्रे। यथा मंत्रः वासुदेव मंत्रः, नारायणाष्टाक्षर मंत्रः, विष्णु मंत्रः, अष्टादशाक्षर मंत्रः, येषां जपेन भगवतः काचित् मूर्ति मंत्र विशिष्टा मूर्तिः अंतःकरणे प्रतिभाति। अत्र यथा एभ्यः सर्वेश्वर मंत्रस्य अत्र उल्लेखः वर्तते। मायामन्त्र बीजस्य और मादन ये प्रणवस्य संश्लेषेण भवति सर्वेश्वर बीजः। तस्य जपेन भगवता अनन्तभोगशयन इत्यादि मूर्तिः तत्र स्फुरिता। स भगवान् निष्कलः सन् आत्मानं त्रिदेवानां स्तुत्यादि सौकर्याय यद्वा येषां कृते येषां प्रश्नादीन् प्रत्युत्तरितुं भगवान् सकलरूपम् आसाद्य एवं विधः जातः। तो प्रमिताक्षरः अस्य संक्षेपेणैव अस्य अर्थः प्रोक्तं। तत्र भवति मन्त्रमूर्तिः। मन्त्रमूर्तेः जनार्दनः। भगवतः मूर्तिः मन्त्रात्मिकः भगवतः विग्रहः भवति। तस्य मन्त्रात्मकस्य विग्रहस्य नाम मन्त्रमूर्तिः। तत्र मन्त्रमूर्तेरेव एतावता उल्लेखः जातः। मातश्री त्रिपुरी परात्परतरे देवी त्रिलोकी महासौन्दर्यार्णवमन्थनोद्भवसुधा प्राचुर्यवर्णोज्ज्वला पुत्यदभानुसहस्रनूतन जपा पुष्पप्रभं ते वपुः स्वान्ते मे स्फुरतु ज्योतिर्मयं वाङ्मयम्। ज्योतिर्मयं वाङ्मयम्। ये भगवत्याः
अपि एवमेव मन्त्रमूर्तिर्भवति। श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा कण्ठादः मध्यकूटस्वरूपिणी शक्तिकूटैकतापन्न कष्टिधो भागधारिणी एवं भगवत्याः मन्त्रमूर्तिः अपि भवति। सर्वमेतत्त्वया प्रोक्तं त्रिपुरा ज्ञानमुत्तमं कामतत्त्वविधानज्ञानं मोक्षतत्त्वपदावधिः। कामतत्त्वस्य कामकलायाः और तत्र तृतीयकूटपठितस्य मोक्षतत्त्वस्य वाग्भवकूटपठितस्य वाग्भवकूटे सारस्वतं विद्यायाः वैदुष्यं पाण्डित्यम् इत्यादीनां प्रापकत्वं मत्कृते भवता सर्वं कथितम्। इदानीं श्रोतुमिच्छामि। इदानीं जपहोमानां विधानं वद शङ्कर, येनानुष्ठितमात्रेण मन्दभाग्योऽपि यस्य किञ्चित् भाग्यादिविधो मान्द्यं वर्तते, प्रज्ञामान्द्यं तु प्रथमेन चिकित्स्यते। भाग्यमान्द्यम् और तत्र प्रोक्तम् एकस्मिन् स्तवने दर्शनात् पापशमनी जपात् मृत्युविनाशिनी पूजिता दुःख दौर्भाग्यहरा त्रिपुर सुंदरी। भगवती दर्शना भगवत्याः दर्शनेन पाप्मा नश्यन्ते। जपात् मृत्युविनाशिनी मन्त्रजपेन मृत्युः नश्यति, अर्थात् मरणधर्मा शरीरादिभ्यः तादात्म्यं शिथिलायते। जपात् मृत्युप्रशमनी पूजिता दुःख दौर्भाग्य, पूजिता इत्यनेन हुता यदा विशिष्टुता इत्यादीनामपि उपलक्षणं भवति। पूजिता दुःख दौर्भाग्यहरा त्रिपुर सुंदरी। पूजनेन हवनेन दुःख दौर्भाग्यादीन् अपाकरोति। सर्वमेतत्त्वया प्रोक्तम्। एवं चतुर्थं पटलं परामृश्य त्रयस्त्रिंशत् सूत्रग्रथिते पंचमे पटले विमर्शनीयानि पदानि विमृश्यन्ते। तच्च होमार्जनादि परम्। तैः समाराधिता देवा प्रसीदन्ति इत्यस्मिन्नर्थे व्यासमुनि महाभारतोक्तिः वर्तते। जपहोम नमस्कारे स्तोत्रेश पुरुषर्षभ दैवतानि प्रसादं हि भक्त्या कुर्वन्ति भारत। साकं वाचं स्पृहणीयान् वदन्ति। जपेन होमेन नमस्कारेण स्तुत्यादिभिः दैवतानि प्रसादं हि भक्त्या कुर्वन्ति मानवा। यदि भक्त्या जप होम नमस्कारादीन् क्रियते चेत् तेन देवतायाः प्रसादं प्राप्नोति। तो देवतायाः प्रसादं नाम अभीप्सितं फलति। ये निष्कामाः सन्ति तेषाम् अन्तःकरणशुद्धिः जायते। एकान्तता मुमुक्षूणाम् एभ्यः कर्तव्याशय विशुद्धिर्भवति कर्मणा जप होम नमस्कारादिभिः। और ये सकामाः सन्ति तेभ्यः यं कामम् अनुसृत्य एतेषाम् अनुष्ठानं क्रियते तान् कामान् प्राप्नुवन्ति। श्रीदेवी त्रिपुरा ज्ञानं त्रिपुरायाः पराशक्तेः सम्बन्धी यद्ज्ञानं तत्त्रिपुरा ज्ञानं। कामतत्त्वविधानज्ञं कामतत्त्वप्रकारानुबन्धी ज्ञानं। कामतत्त्वं कामकला कामकूटम् इत्यादीनां फलं तत्र योषिदाकर्षणम् आरभ्य और मोक्षपर्यन्तं। यतो हि मुमुक्षापि कामना एव भवति, जिज्ञासापि कामना एव भवति। यदि शुद्ध निरवासनं मनः अपि कामनया एव भवति। तत्र उष्ट्र किं भवति कूपनिखानकन्यायेन इदानीं शुभेच्छा जायते, शुभेच्छा अपि कामना एव। शुभेच्छा एव प्रथमा भूमिका भवति ज्ञानस्य। शुभेच्छादिकम् आसाद्य यस्य निष्कामः भवति, यस्य कामना एव यस्य हृदये नास्ति तस्य शुभेच्छा अपि न भवति। यस्य हृदये कीदृशी इच्छा नास्ति तस्य शुभेच्छा अपि न भविष्यति। अत एव कामतत्त्वविधानविधिज्ञानं कामतत्त्वपरानुबन्धिज्ञानं स च शक्त्युन्मेष एव। इच्छाशक्तेरुन्मेष एव कामः भवति। अस्य आगमशास्त्रे स्वेच्छाया प्रथमा त्रुटिः यज्ञानेच्छाक्रियाणाम् ऐकलव्यं भवति तत्सर्वं प्रथमा त्रुटिः इच्छाया प्रथमा त्रुटिः इदानीमपि ये साधकानां हृदये वरीवर्ति। किन्तु इदानीं द्रुतपाठ अतिभीत अतिभयादि प्रसङ्गे तस्याः हृदये आविर्भावः भवति।
सा इच्छाया प्रथमा त्रुटिः सम्पूर्णं सृष्टिजातं व्याप्नोत् तत्त्वमित्यत्र तदा प्रकृतिभूतेन अहमित्यन्त उल्लेखा विमर्शस्वभावं ज्ञानो स्वरूपे भावप्रत्ययः तेन वाग्भवबीजं लक्ष्यते विषयशब्देन विषशब्देन व्याप्तिवाचिना अमृतम् तत्र विषशब्दः पुरा एकवारम् आगतम् अत्र पुनरुक्तिः न भवति इति कृत्वा विषम् अपि अमृतम् विषम् अमृतम् एव भवति विषम् अपि अमृतम् अमृतम् विषशब्देन व्याप्तिवाचिना अमृतम् तेन कामराजवाभव शक्तिबीजानां ज्ञानम् इति एतावता मोक्ष तत्त्वपदावधिः मोक्षं भवति तुरीयम् गिरामाहुरदेवीं द्रुहिणगृहिणीम् आगमविदो हरेः पत्नीं पद्मां हरसहचरीम् अदरितनया तुरीया कापित्वं दुरधिगम निस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म तत्र गिरामाहुरदेवी सारस्वत पाण्डित्यादि प्राप्त्यर्थं द्रुहिणगृहिणो आगमविदो हरे पत्नी पदमा तत्र लक्ष्मी भवति विभव धन धान्य भू गोभू हिरण्य इत्यादि प्राप्त्यर्थम् और शक्तिबीजानां ज्ञानं शक्तिबीजं भवति ज्ञानाय मोक्षाय यद् ज्ञानं तद्भवति शक्तिबीज अथवा योगसिद्ध्यर्थं मोक्षतत्त्वपदावधिः भवति तुरीयं तुरीया कापित्वं दुरधिगमनिस्सीमोहिमा महामाया विश्वं भ्रमयसि परब्रह्म मोक्षस्य तत्त्वं मोक्षस्य भावः तदेव पदं पद्यत तदवधिः भवता भवत्या ये भगवती पृच्छति भगवन्तम् ईश्वरं यत् अहं तावत्पर्यन्तं भवता प्रबोधिता तद् यदा मोक्षस्वभावे पर्यवस्यति तदा कामतत्त्वविधि ज्ञानं प्रोक्तम् इति पूर्वेण सम्बन्धः मोक्षस्य नैव किञ्चित् अत्र परमार्थसारे प्रोक्तं मोक्षस्य नैव किञ्चित् धामासि न चापि गमनमन्यत्र अज्ञानग्रन्थिभिदा स्वशक्त्याभिव्यक्तता मोक्षः मोक्षः परमार्थसारे मोक्ष नाम कश्चित् धाम नास्ति मुक्तिधाम यदा ये इदानीं श्मशानादो मोक्षधाम मुक्तिधाम मुमुक्षुभवनः मोक्षभवनम् इत्यादि ये नामकरणं भवति तद्वत् मोक्षः न तत्र क्वापि न निवसति न चापि गमनमन्यत्र वैकुण्ठशिवलोक मणिद्वीपादि गमनम् अपि मोक्षः न भवति तत् केवलं मोक्षाभास एव स्वशक्ति अभिव्यक्तता स्वशक्तेः आत्मशक्तेर अभिव्यक्तता और अज्ञानग्रन्थेर्भेदनम् एव भवति मोक्षः तत्र अज्ञानग्रन्थिभेदः तस्मिन् सद्बुद्धिः यद्वा अनात्मनि आत्मबुद्धिः यदानीम् अज्ञानवशात् सा ग्रंथि वो अज्ञानवशात् जड़ चेतनमयी ग्रंथि पड़ गई यद्यपि मृषा छूटत कठिन है यहाँ भी एवं श्रूयते गोस्वामी तुलसी दास महाभागस्य गुरवः यतया आसन् नरहरि स्वामिनः अद्वैत संप्रदायस्य महात्मानः आसन् जी समझना बंदों गुरुपद कंज कृपा सिंधु नर रूप हरि नरहरि एवं कृत्वा लिखितं वर्तते संचरणः मानसे नरहरि स्वामिनः अद्वैतवादिनः आसन् तर्हि किन्तु तेषां दीक्षा गुरवः किं रामानन्दाचार्यः आसन् वा नैव जी संच तो येभ्यः ये अद्वैतैः स्वामिभिः पालितः अत एव येषाम् अद्वैतसंस्कारः आसीत् जडचेतनमयी ग्रन्थि पड़ी गई यद्यपि मृधा छूटति कठिन है जडचेतनयोः ग्रन्थिः तु जडः तत् किं वर्तते सिद्धिं निषेधं वा सिद्धिं वा विदधीत कः अजडात्मा प्रमेयं वा अजडात्मा निषेधं वा सिद्धिं वा विदधीत कः तत् अजडात्मनः जडेन तादात्म्यं न भवति जडस्तु अतज्ञः भवति अज्ञातज्ञः जडः भवति जडेन चैतन्येन विश्वङ्गः न सिद्ध्यति चैतन्यस्य जडे तत्र अनात्मभूते
देहादौ यत् अभिनिवेशः वर्तते तादात्म्यबुद्धिः ममत्वादि अभिनिवेशः तादात्म्याध्यासः भवति तेन ग्रन्थिः तो तस्य ग्रन्थि यद्यपि मृषा ग्रन्थिः वस्तुतः भवितुं नैव न शक्नोति किन्तु अस्य ग्रन्थिविमोचने महत् परिश्रमः अज्ञानग्रन्थि मिथ्या बन्धविधूननेन परमानन्दैकतानात्मना यद्यपि बन्धः मृषा मिथ्या तथापि तस्य विधूननं महत् दुष्करं विधूननम् अभिशब्देन एकजन्ममध्ये अपि अदृष्ट अच्छा येन विधानेन मन्दभाग्या अपि प्रसिद्ध्यन्ति अतः मन्दभाग्याः जपहोमादिभिः सुकृतेन पुण्येन ते सर्वे प्रसीदन्ते अज्ञानगन्धिविधा स्वशक्त्यभिव्यक्तता मोक्षः विधानं प्रकारं येन विधानेन मन्दभाग्याः अकिञ्चनाः अभिशब्देन एकस्मिन् अनेकजन्ममध्ये अपि अदृष्टलक्ष्मीवदनता सूच्यते अदृष्टलक्ष्मीवदनता लक्ष्म्याः येषामुपरि गदानीमपि कृपाकटाक्षः नैवापतितः तादृशाः अपि भगवत्याः जप होम इत्यादिभिः इमेभिः सिद्ध्यन्ति अर्थात् तेषां कार्यसिद्धिरपि भवति अभीष्टमपि सिद्ध्यति परभैरव देवता वदनेनैव देहेन समस्तविभूतिभाजनं भवति परभैरव देवता वदनेनैव तत्र परदेवता वदनेनैव परदेवता वदनेन अस्य विच्छेदः कथं स्यात् परदेवता परभैरवदेवता वदनेनैव अच्छा लक्ष्मी वदनता येन न दृष्टः जन्म अदत्यदानाच्च भवेत् दरिद्रः दारिद्र्यभावाच्च करोति पापं पापप्रभावात् नरकं प्रयाति पुनः ग्रह पुनरेव पाप पुनरेव पापम् तो अनेक जन्मपि यने लक्ष्म्याः वदनं नावलोकितं तादृशः अपि भगवत्याः किं जपहोम इत्यादिभिः सिद्ध्यते तो परभैरवदेवता वदने नैव देहेन समस्तविभूतिभाजनं भवति तो एतावता भगवत्याः प्रश्नं तस्य च येन अनुष्ठितमात्रेण मन्दभाग्योपसिद्ध्यति इति भगवती तादृशं त्रिपुराम्बिकायाः जपहोमादिविधानं मत्कृते ब्रूहि इति प्रार्थयति श्रीदेवी उवाच सर्वमेतत्त्वया प्रोक्तं त्रिपुराज्ञानमुत्तमं कामतत्त्वविधिज्ञानम् इत्यादि कामः परमशिवः अत्र कामतत्त्वं परमशिवः ये अर्थरत्नावलीकारः तत्र ऋजुमर्षिकारेण कामतत्त्वं तत्र मोक्षतत्त्वावधि कामस्य तत्त्वं कामतत्त्वं कामः परमशिवः तस्य तत्त्वं परशक्तिस्वरूपा कामकला विधिरिति सकलनिष्कलभावेन विधानं तत्साधनं ज्ञानं तदवगतिः मोक्षतत्त्वत्रयावधि मोक्ष बीज तत्वाख्यात वाग्भव बीज तत्व ख्यात तत्वाख्या वाग्भव बीज तत्व तेन वश्यादिकरणं वा इति मोक्षो मुक्तिः शक्ति शिवसामरस्य प्राप्ति लक्षणम् अत्र वैदिकानां मते शिवतुल्यता यदवा शिवशक्ति सामरस्य प्राप्ति लक्षणं शिवशक्तिः शक्ति ही भवति प्रकाशात्मा और विमर्शात्मा प्रकाश भवति शिवः शक्ति भवति विमर्शात्मा उभयोः ऐक्यं भवति मोक्ष तदपि वाग्भवबीज साधनेन इति वाग्भवे मोक्षरूपिणी इति पदेन दर्शितं पुरस्तात् तत्त्वत्रयावधि आत्मतत्त्व विद्यातत्त्व शिवतत्त्वानां त्रिबीजरूपेण व्यापकत्वमपि कथितमेव इति प्रत्येकबीज साधने प्रयोगे तत् त्रयावधिः त्रिशक्तितत्त्वत्रिवृतकरणत्वावधि बीजावधि व्यासेन प्रतिबीजं समासेन मूलविद्याया व्यासेन अत्र त्रितत्त्वबीज इत्यत्र त्रिशक्तितत्त्वादि त्रिवृतकरणावधि बीजावधि त्रिबीजरूपेण आत्मविद्या शिवविद्या शिव आत्मतत्त्वं विद्यातत्त्वं शिवतत्त्वं प्रच्छन्दतन्त्रे एकतत्त्वविधानं त्रितत्त्वविधानं पञ्चतत्त्वविधानं नवतत्त्वविधानं और षट्त्रिंशत्तत्त्वविधानम् एवं बहुविधं विधानं तत्र स्वच्छन्दतन्त्रे प्रतिपादितं किन्तु अत्र
यदि एकैकस्य बीजस्य पृथक् साधनं क्रियते तर्हि तु एकस्मिन्नेव अक्षरे यथा ये शक्तिबीजे सकार औकार विसर्गे मायान्ततत्त्वे सत्तत्त्वं मायापर्यन्तं सकारः शक्तिपर्यन्तम् औकारः विसर्गः भवति। विसर्गः किं भवति? शिवः। सकारेण द्वितीयं व्याप्तं औकारेण त्रिशूलेन चतुर्थकं विसर्गेण महादेवी पराव्याप्ति उदारिता। एवं भवति एकस्मिन्नेव बीजाक्षरे हृदयानां संयम। किन्तु केषाञ्चित् मते तत्त्वशोधनादिविधौ यत्र त्रिबीजविधाने तत्र माया ऐं बीजस्य भवति आत्मतत्त्वं, क्लीं बीजं भवति विद्यातत्त्वं और सौ बीजं भवति शिवतत्त्वम् और तेन प्रकृति पुरुषपर्यन्तं भवति आत्मतत्त्वं, मायापर्यन्तं भवति विद्यातत्त्वं, शुद्धविद्यामारभ्य शिवपर्यन्तं भवति शिवतत्त्वम्। तो इहा भी स्वगुरुक्रम एव अनुसर्तव्यः। पुस्तके किं लिखितं केन किम् उक्तम् इति इत्यनेन इति नानुसर्तव्यम्। आगम वेदादिवत् आगम प्रक्रिया यतीव गहना वर्तते। ईश्वरोवाच शृणुदेवि प्रोक्ष्यामि त्रिपुरामन्त्रसाधनं जपहोमविधानं तु समीहित फलप्रदम् इति। त्रिपुरामन्त्रस्य साधनं चक्रमभ्यर्च्य विधिवत् सकलं परमेश्वरी मध्यं वा केवलं देवी बाह्यमध्यगतं च वा तदग्र संस्थितो मंत्री सहस्रं यदि वा जपेत् व्रतस्तः परमेशानि ततोऽनन्तफलं जपेत्। तत्र चक्रराजम् अर्घ्यस्थापन पात्रासाधन पूर्वकं यः संपूर्णं चक्रं वा जपेत् यद्वा सकलं जपेत् मध्यमं इतः पूरी उपरि प्रोक्तं सकलम अर्थात अष्टार त्रिकोण बिंदु और केवलम मध्यम वा त्रिकोण मात्रम वा जपे अर्चयेत् यद्वा संहारम बिंदु मात्रम जपे। तो तत्र केवलम अस्य एवं अस्य समाधानं भवति यद् बिन्दौ भवति भूपुरस्य अन्तर्भावः। दशारस्य षोडशदलस्य भवति तत्र सर्वान्नमयचक्रे अन्तर्भावः। अष्टदलस्य भवति अष्टार्यन्तर्भावः। षोडशात् चतुर्दशात् दशात् द्वयोः भवति त्रिकोणेऽन्तर्भावः। एवं अस्य संकेतरूपेण प्रोक्तं चक्रमभ्यर्च्य विधिवत् सकलं परमे सकलं वा कुर्या मध्यम वा केवलम् अर्चयेत् बाह्यमध्यगतं च वा अर्थात् सृष्टिक्रमेण संहारक्रमेण स्थितिक्रमेण वा श्रीचक्रं समभ्यर्च्य तदग्रसंस्थितो मंत्री चक्रस्य पुरतः स्थित्वा सहस्रं यदि वा सहस्र परिमितं मंत्रस्य जपं कुर्यात् चेत् ततो अनन्तफलं लभेत्। तस्य अनन्तफलं प्राप्यते। तो जपः कथं क्रियते? अर्चनायाः अनन्तरं हृदगतं चक्रं तत्रस्थां परमेश्वरीं पूर्वोक्त ध्यानयोगेन संचिन्त्य जपमारभे। तो अस्य जपः पूजायाः विस्तरः जपस्य च विस्तरः श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात् परमार्थावभास। प्रणम्यन्ते स्वामीजी। ये अद्य स्मर्यते तो त्योत्तुल्यं योगीं ग्रस्तुमतिरसात् निःसृता किं युवा मृत्योस्तुल्यं त्रिलोकी की स्वामित्रणा होता है। इदानीं गुप्त नवरात्रा चलति। प्रणम्यन्ते स्वामीचरण अस्मि इदानीं गुप्त नवरात्रा चल जी जी हाँ अद्य द्वितीय नवरात्र योस्तुल्यं त्रिलोकीं ग्रसितुमतिरसात् निःसृता किं युवा किं वा कृष्णाङ्घ्रिपदमश्रीनिगिररुणिता विष्णुपद्या पदव्या प्राप्ता संध्या स्मरारिः स्वयमुदनुदिवेत्तिस्रहित्यूयमानैर्देवैर्दिव्यास्तिषु प्रक्षतमहिषचुषो रक्तधाराः जय। रक्तधारा जयन जी स्वामिचरण।
मातरमे मधुमे प्रभो तुल्यं त्रिलोकीं रसितुमतिरशान् निस्मृता किं नु जिह्वा किं वा कृष्णाङ्घ्रिपद्मद्युतिभिररुणिता विष्णुपद्याः पदव्यः प्राप्ताः सन्ध्याः स्मरारेः स्वयमुतनुतिभिस्तिस्र इत्यूह्यमानाः देवैर्देव्यैस्त्रिशूलाक्षतमहिषजुषो रक्तधारा जयन्ति। मातरमे मधुकैटभौक्रमहिषप्राणा चले गए सन।